जय श्रीमन्नारायण। आज सम्पूर्ण भक्तवृन्दहरूलाई एकादश स्कन्धको 7औं अध्यायको पाठ श्रवण गराउन गइरहेको छु। तदेव रम्यं रुचिरं नवं नवं तदेव स्वस्वन् मनसो महोत्सवं तदेव स्वकार्णवसो सनं नृणां यदुत्तमश्लोकयशो नुगीयते। ओम नमो भगवते वासुदेवाय। अथ सप्तमोऽध्यायः। श्रीभगवानुवाच यदाथ मां महाभाग तच्चिकीर्षि तमेव मे ब्रह्मा भवो लोकपालः स्वर्वासं मे विकाङ्क्षिणः मया निष्पादितं विहत्र देवकार्यमशेषतः यदर्थम् अवतीर्णोऽहम् अंशेन ब्राह्मणार्थितः कुलं वै शापनिर्दग्धं न क्षन्त्यन्तोऽन्यविग्रहात् समुद्रः सप्तमन्येतां पुरीं च प्लावयिष्यति ययोर्वायं मया त्यक्तो लोकोऽयं नष्टमङ्गलः भविष्यत्यचिरात् साधो कलिनापि निराकृतः न वस्तव्यं तयैवेह मया त्यक्ते महीतले जनोर्धर्मरुचिर्भद्र भविष्यति कलो युगे त्वं तु सर्वं परित्यज्य स्नेहं स्वजनबन्धुषु मय्यावेश्य मनः सम्यग् समद्रेग विचरस्वगाम् यदिदं मनसा वाचा चक्षुर्भ्यां श्रवणादिभिः नश्वरं गृह्यमाणं च विद्धि माया मनोमयं पुंसो युक्तस्य नानार्थो भ्रमस गुणदोषभाग कर्म विकर्मेति गुणदोषधियोभिधा तस्माद् युक्तेन्द्रियग्रामो युक्तचित्तम् इदं जगद् आत्मानिक्षस्व विदतम् आत्मानं मय्यधीश्वरे ज्ञानविज्ञानसंयुक्त आत्मभूतः शरीरिणाम् आत्मानुभवनतु तुष्टात्मानान्तरान्यैर्विहन्यसे दोषबुद्ध्यो भयातीतो निषेधान्न निवर्तते गुणबुद्ध्या च विहितं न करोति यथार्भकः सर्वभूतसुहृच्छान्तो ज्ञानविज्ञाननिश्चयः पश्यन् मदात्मकं विश्वं न विपद्येत वै पुनः। श्रीशुक उवाच इति आदिष्टो भगवता महाभागवतो नृप उद्धवः प्रणिपत्याह तत्त्वजिज्ञासुरच्युतम्। उद्धव उवाच योगेश योगविन्यास योगात्मन्योगसम्भव निःश्रेयसाय मे प्रोक्त त्यागः सन्न्यासलक्षणः त्यागोऽयं दुष्करो भूमन् कामानां विषयात्मभिः सुतरां त्वयि सर्वात्मन् भक्तैरिति मे मति सोऽहं ममायमिति मूढमतेर्विगाढ त्वन्मायया विरचितात्मनिशानुबन्धे त्वत्तञ्जसा निगदितं भवता यथाहं संसाधयामि भगवन्ननुसाधिवृत्यं सत्यस्य ते सदृश आत्मनोऽयं वक्तारमीश विबुधेष्वपि नानुचक्षे सर्वे विमोहितधियस्तव मायये मे ब्रह्मादयस्तनुभृतो वैरर्थभावः तस्माद् भवन्तमनवद्यमनन्तपारं सर्वज्ञमीश्वरमकुण्ठविकुण्ठधिष्णं निर्विण्णधीरहमोह वृजिनाभितप्तो नारायणं नरसखं शरणं प्रपद्ये। श्रीभगवानुवाच प्रायेण मनुजालोके लोकतत्त्वविचक्षणः समुद्धरन्ति आत्मानम् आत्मनैवानुभासयत आत्मनो गुरुरात्मैव पुरुषस्य विशेषतः यत्प्रत्यक्षानुमानाभ्यां श्रेयोसावनुविन्द्यते पुरुषत्ते च मां धीरा साङ्ख्ययोगविशारदा अविस्तरां प्रपश्यन्ति सर्वशक्त्युपबिम्भृतम् एकविचित्रचतुष्पादो बहुपादथापदः बह्यः सन्ति पुरसृष्टा तासां मे पौरुषी प्रिया अत्र मार्गयन्त्यद्वः युक्ता हेतुभिरीश्वरं गृह्यमाणैर्गुणैर्लिङ्गैरग्राह्य मनुमानतः अत्राप्युदाहरन्ति माम् इतिहासं पुरातनम् अवधूतस्य संवादं यदोरमिततेजस अवधूतं द्विजं कश्चित् चरन्तं मकुतो भयं
कविं निरीक्ष्य तरुणं यदुप्रपक्ष धर्मवीर यदुरुवाच कुतो बुद्धिरियं ब्रह्मन्न कर्तुः सुविशारदा यमासाद्य भवान् लोकं विद्वांसरति बालवद् प्रायो धर्मार्थकामेषु विविधसायां च मानवः हेतु नैव समीहन्ते आयुषो यशस्त्रिय तं तु कल्पकविर्दक्ष सुभगो मृतभाषण न कर्ता नेशे किञ्चित् जडोन्मत्तपिशाचवत् जनेषु दह्यमानेषु कामलोभदवाग्निना न तप्यसेऽग्निना मुक्तो गङ्गाम्बस्तैवद्दीपः त्वं हि न पृच्छतां ब्रह्मन् अन्यनानन्दकारणं ब्रूहि स्पर्शविहीनस्य भवत केवलात्मनः। श्रीभगवानुवाच यदुनैवं महाभागो ब्रह्मण्येव सुमेधसा पृष्ठः सवाजितः प्राह प्रशयावनतं द्विजः। ब्राह्मण उवाच सन्ति मे गुरवो राजन् बहवो बुद्धिपाश्रिता यतो बुद्धिमुपादाय मुक्तोटामिह तान् शृणु पृथिवी वायुराकाशमापोऽग्निश्चन्द्रमा रविः कपोतो अजगर सिन्धु पतंगो मधुकृद्गज मधुहा हरिणो मीन पिंगला कुररोर्भक कुमारी सरकृत सर्प उर्णनाभि सुपेशकृद एतमे गुरवो राजन् चतुर्विंशतिराश्रिता शिक्षा प्रीतिभिरेतेषान् अन्वशिक्षमिहात्मना यतो यदनुशिक्षामि यथाह नाहुसात्मजा तत्तथा पुरुषव्याघ्र निबोध कथयामि ते भूतैराक्रम्यमाणोऽपि धीरो देववशानुगैः तद्विद्वान् चलेन मार्गान् अन्वशिक्षं क्षितिर्व्रतं स्वसदपरार्थ सर्वेह परार्थैर्कान्तसम्भव साधु शिक्षेत भूभृतो नगशिष्य परात्मतां प्राणवृत्त्यैव सन्तुष्यैर् मुनियैर्वेन्द्रियैः प्रियैः ज्ञानं यथा नश्येत नावकिरीतवाङ्मनः विषये स्वाभिसंयोगी नानाधर्मेषु सर्वतः गुणदोषव्यपेतात्मा न विसज्जित वायुवत् पार्थिवेष्विह देहेषु प्रविष्टत्तद्गुणाश्रयः गुणैर्न युज्यते योगी गन्धे वायुरिवात्मदृक् अन्तर्हितश्च स्थिरजङ्गमेषु ब्रह्मात्मभावेन समन्वयेन व्याप्तावच्छेदमसङ्गमात्मनोर्मुनिर्नभस्त्वं विदतस्य भावैर् तेजो वर्णमयैर्भावैर्मेघाद्यैर्वायुनैरितैः न स्पृश्यते नभस्तद्वत् कालसृष्टेर्गुणैर्पुमान् स्वच्छः प्रतिकृतः स्निग्धो माधुर्यस्तीर्थभूनृणां मुनिः पुनात्यपां मित्र मिक्षोस्पर्श सकीर्तनैः तेजस्वी तपसा दीप्तो दुर्दशोदरभाजनः सर्ववाक्षोऽपि युक्तात्मा न दत्ते मलमग्निवत् क्वचिच्छन्नः क्वचित् पृष्ठः उपास्यः श्रेय ईक्षतां भुङ्क्ते सर्वत्तदात्रीणां दहन् प्रागुतराशुभं स्वमायया सृष्टमिदं सदक्षं लक्षणं विभोः प्रविष्ट ईयते तत्तद् स्वरूपोऽग्निरिवैधसि विषसर्गाद्यसामान्ता भावादेहस्य नात्मनः कलानामिव चन्द्रस्य कालेन व्यक्तवर्त्मना कालेन योगवेगेन भूतानां प्रवाप्ययो नित्यावपि न दृश्येते आत्मनोऽग्निर्था यथार्चिषां गुणे गुणार्नुपादत्ते यथा कालं विमुञ्चति न तेषु युज्यते योगी गोविर्भा इव गोपतिः बुध्यते स्वेन भेदेन व्यक्तिस्त इव तद्गत लक्ष्यते स्थूलमतिभिरात्मा चावस्थितोर्कवद् नातिस्नेह प्रसंगो वा कर्तव्यः क्वापि केनचित् कुर्वन् विदित संतापं कपोत इव दीनदी कपोतः कश्चनारण्ये कृतनीडो वनस्पतौ कपोत्या भार्यया साधोर्मुवास क्वचित् समः कपोतो स्नेहगुणित हृदयो गृहधर्मिणो दृष्टिं दृष्ट्याङ्गमङ्गेन बुद्धिं बुद्ध्या बबन्धुतः शय्यासनाटनस्थान व्रता क्रीडासनादिकं मिथुनी भूय विस्रब्धो चेरतो वनराजिषो यं यं वाञ्छन्ति सा राजन् तर्पयन्तनुकम्पिता
तं तं समानयत कामं कृष्णेनाप्यजितेन्द्रियः कपोति प्रथमं गर्भं गृणति काल आगते अंडानि शुशुभे नीडे सपत्यो सन्निधौ सतिः तेषु काले व्यजायन्त रचिता वयवाहरे शक्तिभिर्दुर्विभाव्याभिः कोमलांग तनूरुहा प्रजापपोषतो पीतो दंपति पुत्र वत्सलो शुणन्तो कुजितं तासां निवृत्तो कलभासितैः तासां पतत्रेषु स्पर्शै कुजितैर्मुग्धचेष्टितैः प्रत्युद्गमैर्दीनानां पितरो मुदपामापतुः स्नेहानुबद्धहृदयान् वन्योन्यं विष्णुमायया विमोहितो दीनधियो शिशून् पपुसतो प्रजा एतदा जग्मुतुस्तासाम् अन्नार्थं तौ कुटुम्बिनौ परितः कानने तस्मिन् अर्थिनौ चिरतुश्चिरं दृष्ट्वा तान् लुब्धक क्वचिद् यदृच्छातो वनेचर जगृहे जालमातत्य चरतः स्वरयान्तिके कपोतश्च कपोती च प्रजापोषे सदुत्सकौ गतो पोषणमादाय स्वनिडम् उपजग्मतुः कपोती स्वात्मजान् वीक्ष बालकाञ्जालसंवृतान् तानभ्यधावत् क्रोशन्ति क्रोशतो वृषदुःखिताम् साथ कृतस्नेहगुणिता दीनचित्ता जमायया स्वयं चाभ्यदतसी च बद्धन् पश्यन् अपस्मृति कपोदश्चात्मजान् बद्धन् आत्मनोऽप्यधिकान् प्रियान् भार्यां चात्मसमां दीनो विललापाति दुःखितः अहो मे पश्यतां पायम् अल्पपुण्यस्य दुर्मते अतृप्तास्य कृतार्थस्य गृहस्थैर्वर्गिको हतः अनुरूपानुकूला च यस्य मे पतिदेवता शून्ये गृहे मां संत्यज्य पुत्रैश्वर्याति साधुभिः सोऽहं शून्ये गृहे दीनो मृतदारो मृतप्रज जिजीविषे किमर्थं वा विदुरो दुःखजीवितः तांस्तथैवावृताशिर्भिर्मृत्युग्रस्तान् विचेष्टत स्वयं च कृपणः शिक्षो पश्यन्नप्यबुधो पतत तं लब्धा लुब्धकः क्रूरः कपोत गृहमेधिनं कपोतकान् कपोतिं च सिद्धार्थः प्रयो गृहम् एवं कुटुम्बशान्तात्मा द्वन्द्वरामः पतत्रिवत् पुष्णन् कुटुम्बं कृपणः सानुबन्धो वसीदति यप्राप्य मानुषं लोकं मुक्तिद्वारम् अपावृतं गृहेषु खगवत् सक्तं स्तमारूढं च्युतं विदुः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे सप्तमोऽध्याय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः।